प्रौढशाला संस्कृत व्याकरण छात्रेभ्यः सर्वेभ्यः स्वागतम्। अद्यतन विषयः अस्ति प्रयोगाः। टुडेस् टॉपिक इन अवर ग्रामर क्लास शल बी प्रयोगाः। वी शल बी कंटिन्यूइंग द कृदंतानां प्रयोगाः। जस्ट एज अ रिविजन वी विल गो थ्रू द टेबल वंस अगेन। प्रयोगाः त्रिविधाः। कर्तरी कर्मणि भावे प्रयोगः। कर्तरी प्रयोगे कर्तृपदं प्रथमा विभक्त्यन्तं भवति। कर्मपदं द्वितीया विभक्त्यन्तं भवति। क्रियापदं कर्तृपदं अनुसरति। क्रियापदं तवतु प्रत्ययान्तः भवति। कर्मणि प्रयोगे कर्तृपदं तृतीया विभक्त्यन्तं भवति। कर्मपदं प्रथमा विभक्त्यन्तं भवति। क्रियापदं कर्मपदं अनुसरति। क्रियापदं तप्रत्ययान्तं भवति। भावे प्रयोगे कर्तृपदं तृतीया विभक्त्यन्तं भवति। कर्मपदं न भवति। प्रथमा विभक्तौ एकवचने नपुंसकलिंगे एव भवति क्रिया। तप्रत्ययान्तं भवति क्रियापदं। कर्तरी प्रयोगे कर्तुः प्राधान्यं। कर्मणि प्रयोगे कर्मणः प्राधान्यं। भावे प्रयोगे क्रियायाः प्राधान्यम् इति अस्माभिः अवगतमेव। तत्र उदाहरणार्थं वयं तत्र कानिचन वाक्यानां प्रयोगपरिवर्तनं कृतवन्तः। सः पुस्तकं पठितवान्। अत्र पठितवान् इति शब्दः तत्शब्द पुल्लिङ्गरूप सः इति शब्दम् अनुसरति। कर्तरी प्रयोगे अस्ति। कर्मणि प्रयोगे वयं अस्माभिः परिवर्तनं क्रियते चेत् तेन पुस्तकं पठितम् इति आगच्छति। तत्र पठितम् इति तप्रत्ययान्तशब्दः। पुस्तकम् इति पदस्य कर्मपदस्य लिङ्गं वचनञ्च अनुसरति। तौ पुस्तकं पठितवन्तौ। अत्रापि एवमेव ताभ्यां पुस्तकं पठितम् इति भवति। बालिकाः पुस्तकं पठितवत्यः इत्यत्रापि बालिकाभिः पुस्तकं पठितम् इति भवति। एवञ्च तत्र कर्मणि प्रयोगे क्रियापदं कर्मपदम् अनुसरति। अत्र कृदन्तानां विषयः इति कारणात् तत्र कर्मपदस्य लिङ्गं वचनञ्च तप्रत्ययान्तक्रियापदम् अनुसरति इति ज्ञेयः। एवमेव वयं पुस्तकं पठितवन्तः इत्यत्रापि अस्माभिः पुस्तकं पठितम् इति आगच्छति। युवां पुस्तकं पठितवन्तौ इत्यत्रापि युवाभ्यां पुस्तकं पठितम्। एतत् सर्वम् अस्माभिः दृष्टम्। इदानीम् अग्रे सरामः। ये केऽपि वक्तुमिच्छन्ति कृपया हस्तम् उपरि कुर्वन्तु, तदनुसारम् अहं पृच्छामि। Those who want to answer, please raise your hands. Veena Honnatti. Veeraha yodaha ashwam arvudhavan. Veerena yodhena ashwam arvudhavan. Ashwaha veerena yodhena ashwaha arvudham. Ashwaha, ashwaha yat kriyapadam asti, tat karmapadam kim atra? Karmapadam ashwam asti. कर्मणि प्रयोगवाक्ये कर्मपदं किं? कर्मणि अश्वः वा अश्वं वा? हा अश्वः अथवा अश्वः। तर्हि क्रिया अश्वः इति शब्दम् अनुसर्तव्यं। क्रियया अश्वः इति शब्दस्य अनुसरणं करणीयम्। तव तु प्रत्यय एव अस्ति, आरूढवान् एव अस्ति, एकवचने एव अस्ति। वीरेण योधेन अश्वः आरूढः आरूढवान् इति अस्ति। परिवर्तनं भवति वा न भवति? अहं परिवर्तनं भवत्येव। तत्र वी शुड् फालो द स्टेप्स्। द गिवन् सेण्टेन्स् इस् इन् कर्तरी प्रयोग, इट् हेस् टु बि कन्वर्टेड् टु कर्मणि प्रयोग। वीरेण योधेन अश्वः। नौ द क्रियापदं विच् हेस् टु कम् शल् बि तप्रत्ययान्तशब्द and it should follow ashwaha ashwaha arudaha bhavati va ashwaha arudaha aham ekvaram vadami etasya vakyasya. Dhanyavadaha Veena bhagini. Veeraha yodaha ashwam arudhavan. The when we go step by step, the first step is to identify the kartru karma kriya. Veeraha yodaha is the kartru padam, ashwam is the karma padam, arudhavan is the kriya padam. It is a tap तवतु प्रत्ययान्त शब्दः पुल्लिङ्गः।
बिकॉज योधः इज पुल्लिंग आरूढ़वान इज पुल्लिंग आरूढ़वान इज फॉलोइंग योधः देयर फोर दिस एंटायर सेंटेंस इज इन कर्तरी प्रयोग इट हैज टू बी कन्वर्टेड टू कर्मणि प्रयोग एंड बिकॉज ऑफ द प्रेजेंस ऑफ ए कर्म पदम विच इज अश्वम नाउ इन दिस सेंटेंस वीरः योधः इज इन प्रथमा विभक्ति अश्वम इज इन द्वितीय विभक्ति एकवचन आरूढ़वान इज पुल्लिंग प्रथमा विभक्ति एकवचन Now, when we convert to Karmani Prayoga, we have to convert word by word. Viraha is a visheshana to Yodaha. So, Viraha and Yodaha can go together. Viraha will become Tritiya Vibhakti. It will become Virena. Yodaha will become Tritiya Vibhakti. In Karmani Prayoga, it will become Yodhena. Ashwam is Dvitiya Ekavachana. It has to be converted to Prathama Ekavachana. It will become Ashwaha. When converted, it will become Ashwaha. Now, the New Kriya Padam, which is going to come in Karmani Prayoga, should follow Ashwaha. Now, Ashwaha is Pullinga, Ekavachana, Prathama Vibhakti. Therefore, the new Kriya Padam, which should come, should be Tapratyanta Shabda, Pullinga, Prathama Vibhakti, Ekavachana. So, Arudaha is the form in Pullinga, Prathama Vibhakti, Ekavachana. Therefore, the sentence in Karmani Prayoga, is Virena Yodhena Ashwaha Arudaha. I hope everybody understood what are the steps that we should follow, we should have in our mind when we do the Prayoga. Lata Piyan. Ram Ram Mohadeva. Ram Ram Ram. And should I tell the step or the full sentence? Should I tell each step, Mohadeva? In summary, you can tell. Okay. Bahavah. जनाः नदीं गतवन्तः सो बहवः जनाः इज द कर्तृपदम् नदीम् इज द कर्मपदम् गतवन्तः इज द क्रियापदम् हियर द गतवन्तः इज इन द तवतु प्रत्यय एंड इट फॉलोज द बहवः जनाः कर्तृपदम् सो इट इज इन कर्तरि प्रयोगः नाउ वी हैव टू कन्वर्ट दिस इन कर्मणि So, Bahavaha Janaha is Prathama Vibhakti Bahuvachanam, which we have to convert to Tritiya Vibhakti Bahuvachanam. So, it becomes Bahu Bihi Janaihi. Bahu Bihi Janaihi. Bahu Bihi Janaihi. And Nadim is Dvitiya Vibhakti Ekavachanam. So, we have to convert that to Prathama Vibhakti एकवचनम सो नदी एंड गतवंतः इट इज इन तवत प्रत्यय इन कर्मणि इट शुड बी त प्रत्यय नदी इज स्त्रीलिंग एकवचन सो द क्रियापद शुड फॉलो नदी एंड सो द क्रियापद शुड बी स्त्रीलिंग एकवचन सो दैट इज गता सो बहुभिः जनैः नदी गता एक्सेलेंट धन्यवादः लक्ष्मी नरसिम्हन डू यू जस्ट वांट मी टू गिव द फाइनल आंसर हां इफ यू कैन इफ यू मेक अ मिस्टेक आई विल आस्क क्वेश्चंस ओके नो वरीज रामेण सीतया सह वनं गतम रामेण सीतया सह वनं उत्तमं धन्यवादः नाउ इन दिस सेंटेंस द मोस्ट इंपोर्टेंट थिंग इज सीतया सह Sitaya Saha is a word which is in Tritiya, Sitaya is in Tritiya Vibhakti and we don't have, except in Karmani, we don't have, in Kartari, if some word is in Tritiya Vibhakti, then it doesn't participate in the conversion process. That is the point we should understand here. So once we analyze that Ramaha Sitaya Saha Vanam Gatavan is in Kartari Prayoga, And Ramaha, Vanam, Gatavan, these are the three words which gets converted. The other words which are there in the sentence do not participate in the Prayoga conversion. That is what we have to understand in this sentence. So, Sitaya Saha, even in the converted sentence, it remains the same. Dhanyavadaha. One more sentence can you do, Bhagini? Ayodhyayaha Janaha. Ayodhyayaha Janaihi. दुखेन रामः अनुसृतः So the given sentence is in which prayoga? Given sentence is in kartari because anusritavantah is a tavatu and it is relating to janaha. Janaha.
उत्तमम्, सो इट हैज टू बी कन्वर्टेड टू कर्मणि. सो वंस मोर कैन यू अयोध्यायाः षष्ठी. So Ayodhya's people, Shashti will remain the same. So Ayodhyayaha Janaha has to become Tritiya Bahuvachanam, Janaihi. Dukhena again will remain the same. Ramaha will become Prathama, Ramam will become Prathama Ekavachanam, Ramaha. And now Anusritaha will be the Ta Pratyaya relating to Ramaha. Uttamam. Dhanyavada. रामकृष्णराव बालकः त्वरया भोजनं कृतवान् बालकेन त्वरया भोजः कृतः भोजनं बिकम्स भोजनम ओनली भोजनम भोजनम बालकः बालकेन त्वरया भोजनं कृतम् उत्तमं धन्यवादः सर थैंक यू सर धन्यवादः प्रज्ञा महोदय तः धनिकः दरिद्राय भिक्षुकाय धनं दत्तवान् सः धनिकः इज द कर्तृपदम् धनं इज द कर्मपदम् दत्तवान् इज द क्रियापदम् दिस हैज टू बी कन्वर्टेड इन टू कर्तरी प्रयोग सः कर्मणि प्रयोगः सह धनिकः विल बिकम तेन धनिकेन दरिद्राय भिक्षुकाय विल रिमेन द सेम धनम विल रिमेन धनम दत्तवान इट हैज टू गेट कन्वर्टेड इनटू त प्रत्यय एंड इट हैज टू फॉलो धनम दत्तम दत्तम उत्तमम् उत्तमम् सो इफ यू हैव अकर्मक धातुस सेम थिंग विल हैपन वी हैव एज पर द टेबल व्हाट वी हैव सीन इज द तप्रत्यांत शब्द विल बी नपुंसकलिंग एकवचन ओनली नाउ कैन समबडी रीड दिस रोहन भरद्वाज राम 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 अकर्मक धातूनां भावे प्रयोगः कर्तृपदं तृतीया विभक्तौ भवति भवति त्वक्त प्रत्ययान्तः नपुंसकलिङ्गे एकवचने भवति बालः सुप्तवान् बालकेन बालः सुप्तवान् विल बिकम बालकेन सुप्तम् सर्वे हसितवन्तः विल बिकम सर्वैः हसितम् वयं पठितवन्तः विल बिकम अस्माभिः पठितम् दिस इज बिकॉज ऑफ भावे प्रयोग कन्वर्शन एक्सेलेंट धन्यवादः धन्यवादः सर्वरोहिता यस सर बालः पठितवान् सो शुड वी कम कन्वर्टेड इनटू भावे प्रयोग बालः उत्थितवान् सर इट शुड बी तृतीय विभक्ति सो बालः विल बिकम बालेन Now the kriyapada should be napumsakalinga ekavachana prathama vibhakti ekavachana that's all uttitam uttitam that's all okay, very good dhanyavada nagaratnam chatraah upavishtavantah sarve chatraah chatraihi upavishtavantah chatraihi उपविष्टवन्तः नपुंसकलिङ्ग एकवचन दट्स् ऑल प्रथमा विभक्ति एकवचनं उपविष्टः उपविष्टः इस् पुल्लिङ्ग उपविष्टं उपविष्टं सर्वे व्हाट अबाउट सर्वैः सर्वे आल्सो विल बिकम सर्वैः सो व्हाट इज द फाइनल आंसर सर्वैः छात्रैः उपविष्टम् उत्तमम् धन्यवादः सुकन्या भगिनी राम राम महोदय हा एषः सम्यक् लिखितवान् एतैः एषः इज एकवचन या एषः सो एतैः सम्यक् लिखितम् एतैः एतैः इज बहुवचन एषः एतौ एते सॉरी सॉरी
सम्यक् लिखितम् What is samyak here? What is it doing here? Samyak means well. Well, so it is an avyaya. Avyaya. So it is not a karma pada. It is an avyaya. So we should not confuse that the second word will always be karma pada. So eshaha is katrupada. That's why it is etena. Likitham is kriya pada. Bhave prayoga, we don't have karma pada. So likitham. So etena samyak likitham. वेरी गुड धन्यवाद कल्याणी महेश कथा अत्र आगतवान बिकम्स त्वया त्वया कथा दिस इज इन कर्मणि प्रयोग तवत् रूपो सो त्वया कथा अत्र बिकम्स अत्र विल अत्र इज अव्यय सो अत्र रिमेंस सेम अत्र त्वया कदा फर्स्ट दिस विच प्रयोग इज दिस दिस इज इन कर्मणि प्रयोग सॉरी कर्तरी प्रयोग कर्तरी प्रयोग दिस इज इन कर्तरी प्रयोग इट हैज टू बी कन्वर्टेड टू कर्मणि कर्मणि प्रयोग सो त्वम बिकम्स त्वया वेयर इज द कर्म पदम हियर त्वम कदा अत्र आगतवान सो कदा इज अ कर्म हाउ डू यू आइडेंटिफाई अ कर्म पदम it is in actually dvitiya vibhakti ekavachanam is it dvitiya vibhakti ekavachanam kada kat no so then no ha no. and one more thing tvam kim we should ask the question okay along with the kartru padam kim kam or kam tvam kam agatavan tvam kim agatavan tvam kam agatavan okay. if we get the answer then that answer which we get in dvitiya vibhakti is a karma padam Now, okay sir, here yeah. in this case tvam if we ask the question we are not getting yes correct so yeah. if we don't get that answer then we should convert into bhave prayoga okay if there is no so tvaya katha atra agatam is that correct excellent okay. perfect thanks okay thank you sir धन्यवादाः प्रगुण पुराणिक राम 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 सर सर्वे देवाः भयेन अमरावत्याः पलायितवन्तः सर्वेण सर्वैः देवैः भयेन अमरावत्याः अहमेव पठामि पृच्छामि सौम्या हेच राम राम सर राम राम मम अग्रजाः बहोः कालात् पूर्वमेव प्रस्थितवन्तः बहोः कालात् पूर्वमेव प्रस्थितवन्तः सो मै एल्डर् सिस्टर्स् हाव् स्टार्टेड् लाङ्ग् बिफोर् दिस् इस् द मीनिङ्ग् आफ् द सेण्टेन्स् मम इस् अस्मत् शब्द द्वितीय विभक्ति अग्रजाः इस् बहुवचन स्त्रीलिङ्ग सो शुड् वि कन्वर्ट् दट् मम आल्सो टु प्रथम तृतीय विभक्ति मम इस् विच् विभक्ति यु सेड् द्वितीय विभक्ति सो केन् यु टेल् द अस्मत् शब्द अहम् आवां वयं मम मा आवां मां मां मा माम् अच्छा मां मा आवां नौ अस्मान् नः ओ मम इस् षष्ठी विभक्ति सर ओके सो नाउ यू अंडरस्टूड व्हाट टू डू विद इट मम अग्रजाभिः अग्रजाः इस् रमाः ओके अग्रजाभिः
मम अग्रजाभिः बहोः कालात् पूर्वमेव प्रस्थितम्। उत्तमं, धन्यवादाः। ओ अग्रजाः, ऐ टुक् इट् अस् स्त्रीलिङ्ग, इन् दिस् दे हव् टेकन् इट् अस् पुल्लिङ्ग, पुल्लिङ्ग। अग्रजः, अग्रजौ, अग्रजाः, अग्रजा, अग्रजे, अग्रजाः, बोत् केन् बि टेकन्। एनिवे, आन्सर् इस् करेक्ट्, वाट् एवर् यु सेड् इस् करेक्ट्। प्रस्थितवत्यः इट् शुड् हव् बीन्, देन् इट् वुड् हव् बिकम् स्त्रीलिङ्ग। सो वाट् प्रज्ञा सेस् इस् करेक्ट्, वि शुड् हव् डन् इट् अस् अग्रजैः, मम अग्रजाः, वि शुड् टेक् इट् अस् एल्डर् ब्रदर्स् ओन्लि बिकास् आफ् प्रस्थितवन्तः। प्रस्थितवन्तः इस् पुल्लिङ्ग। धन्यवादाः प्रज्ञामति। सो द सेण्टेन्स् वन्स् मोर् सौम्या हरीश्कुमार्, केन् यु रीड् द सेण्टेन्स् अण्ड् वन्स् मोर् डू इट्? यस् सर्। मम अग्रजाः बहोः कालात् पूर्वमेव प्रस्थितवन्तः। So that will become, since prasthitavantaha is pullinga, so it should, the kartru padam is in pullinga, pullinga, agrajaha. So when we convert, it will become mama agrajaihi bahoh kalat purvameva prasthitam. Uttamam. Sir, what will it become if it is in strilinga, prasthitavantaha, what will it be? Tavatu pratyaya strilinga, prasthitavati, prasthitavatyo, prasthitavatyaha. Oh yeah, okay. Prasthitavata, will it be prasthitavata? No, oh, here, prasthitavatyaha it will be, in kartari prayoga. In kartari. Ah. Okay. In bhave prayoga, it is always napumsakalinga, ekavachana. Yeah. So, prasthita vantya. No change, prasthitam only in bhave prayoga. No, so in kartari prayoga. Prasthita vatyaha. Prasthita vatyaha. Prasthita vati, gatavan, gatavati, gatavat. So, gatavati if you take, aham graham gatavati. Gatavati, gatavatyo, gatavatyaha. Prasthitavati, prasthitavatyo, prasthitavatyaha. Okay, okay.